अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः
अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः स्मृतगामी स्वभक्तानाम् उद्धर्ता भवसङ्कटात् अनसूय अत्रि सम्भूतो दत्तात्रेयो दिगम्बरः ॐ
అనసూయ అత్రి సంభూతో దత్తాత్రేయో దిగంబరః అనసూయాత్రి సంభూతో దత్తాత్రేయో దిగంబరః స్మృతగామీ స్వభక్తానాం ఉద్ధర్తా భవ సంకటా కృతగామీ స్వభక్తానాం ఉద్ధర్తా భవ సంకటాత్ అనసూయ అత్రి సంభూతో దత్తాత్రేయో దిగంబరః అనసూయాత్రి సంభూతో దత్తాత్రేయో దిగంబరః అనసూయ అత్రి సంభూతో